उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। श्रीविद्यां शिववामभागनिलयां ह्रींकारमन्त्रोज्ज्वलां श्रीचक्राङ्कितबिन्दुमध्यवसतिं श्रीमत्सभानायिकां श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। नानायोगिमुनीन्द्ररुत्सुवसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। शिव राम कृष्ण गोविन्द नरहरि नारायण काशी विश्वनाथ। शिव राम कृष्ण गोविन्द नरहरि नारायण काशी विश्वनाथ। शिव राम कृष्ण पण्डरपुरवास श्री पाण्डुरङ्ग चिदम्बरेश्वर श्रीनटराज। पण्डरपुरवास श्री पाण्डुरङ्ग चिदम्बरेश्वर श्रीनटराज। नतजनपाला नवग्रहरूपा नतजनपाला नवग्रहरूपा पार्वती सुकुमार गणपति स्कन्द शिव राम कृष्ण गोविन्द नरहरि नारायण काशी विश्वनाथ। शिव राम कृष्ण कामाक्षि मीनाक्षि काशी विशालाक्षि जगदम्ब शारद लक्ष्मी गौरी। कामाक्षि मीनाक्षि काशी विशालाक्षि जगदम्ब शारद लक्ष्मी गौरी। भुवनेश्वरी राजा राजेश्वरी भुवनेश्वरी राजा राजेश्वरी शिवशंकरी परमेश्वरी। आदिपराशक्ति अखिलाण्डेश्वरि आदिपराशक्ति अखिलाण्डेश्वरि शिवरामकृष्ण गोविन्द नरहरि नारायण काशी विश्वनाथ शिवरामकृष्ण। अञ्जन सुकुमार श्री आञ्जनेय मन्त्रालयवास श्री राघवेन्द्र अञ्जन सुकुमार श्री आञ्जनेय गणिगापुरवास श्री दत्तात्रेय गुरुवायुर्पुरवास गुरुवायुरप्पा गुरुवायुर्पुरवास गुरुवायुरप्पा गुरुवायुर्पुरवास गुरुवायुरप्पा गुरुवायुर्पुरवास गुरुवायुरप्पा शबरिमलै वास शरणमय्यप्पा शबरिमलै वास शरणमय्यप्पा मत्स्यकूर्मधर दशविधरूपा मत्स्यकूर्मधर दशविधरूप अतिशुभदायक आनन्दरूप शङ्कुचक्रधर तिरुपतिवास शङ्कुचक्रधर तिरुपतिवास कलियुग वरदा श्री गोविन्द कलियुग वरदा श्री गोविन्द शिवरामकृष्ण गोविन्द नरहरि नारायण काशी विश्वनाथ शिवरामकृष्ण।